श्री गणेशाय नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो माम आहम जानी गर्भधमा त्वं जासि गर्भधम्मा गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत्युष्णीः काकुत्सुचिभिः संयन्तत्वा द्विपदायाश्चतुष्पदास्त्रिपदायाश्च कटुपदाः विच्छन्दायाश्च सच्छन्दाः शुचिभिः संयन्तत्वा सहस्तोमाः सह छन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वेखां पन्थामनुदृह्य धीरा अन्वालेभिरेरथ्यो नरस्मिन् ॐ जाग्रतो दूरमुदयति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मनीषिणो जगने कृण्वन्ति विदथे क्षुधीराः यत्पूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुतचेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मां नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिग्रहीतममृतेन सर्वं येन यज्ञस्थायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजुर्मुखी यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिन् शितगुं सर्वमोतं प्रजाना तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरस्वानिवयन्मनुख्या नेनीयतेभिः सुहृवाजिनैव प्रतिष्ठं यदजिरं जविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु। हरि ओं रुद्रपाठे प्रथमोऽध्यायः।